ॐ श्री परमात्मने नमः। ॐ श्री परमात्मने नमः। अथ एकादशोऽध्यायः। अथ एकादशोऽध्यायः। विश्वरूपदर्शनयोगः। विश्वरूपदर्शनयोगः। अर्जुन उवाच। अर्जुन उवाच। मदनुग्रहाय परमं। मदनुग्रहाय परमं। गुह्यमध्यात्मसञ्ज्ञितम्। गुह्यमध्यात्मसञ्ज्ञितम्। यत्त्वयोक्तं वचस्तेन। यत्त्वयोक्तं वचस्तेन। मोहोऽयं विगतो मम। मोहोऽयं विगतो मम। भवाप्ययौ हि भूतानां। भवाप्ययौ हि भूतानां। श्रुतौ विस्तरशो मया। श्रुतौ विस्तरशो मया। त्वत्तः कमलपत्राक्ष। त्वत्तः कमलपत्राक्ष। माहात्म्यमपि चाव्ययम्। माहात्म्यमपि चाव्ययम्। एवमेतद्यथार्थत्वम्। एवमेतद्यथार्थत्वम्। आत्मानं परमेश्वर। आत्मानं परमेश्वर। द्रष्टुमिच्छामि ते रूपम्। द्रष्टुमिच्छामि ते रूपम्। ऐश्वरं पुरुषोत्तम। ऐश्वरं पुरुषोत्तम। मन्यसे यदि तच्छक्यम्। मन्यसे यदि तच्छक्यम्। मया द्रष्टुमिति प्रभो। मया द्रष्टुमिति प्रभो। योगेश्वर ततो मे त्वम्। योगेश्वर ततो मे त्वम्। दर्शयात्मानमव्ययम्। दर्शयात्मानमव्ययम्। श्रीभगवानुवाच। श्रीभगवानुवाच। पश्य मे पार्थरूपाणि। पश्य मे पार्थरूपाणि। शतशोऽथ सहस्रशः। शतशोऽथ सहस्रशः। नानाविधानि दिव्यानि। नानाविधानि दिव्यानि। नानावर्णाकृतीनि च। नानावर्णाकृतीनि च। पश्यादित्यान् वसून् रुद्रान्। पश्यादित्यान् वसून् रुद्रान्। अश्विनौ मरुतस्तथा। अश्विनौ मरुतस्तथा। बहून्यदृष्टपूर्वाणि। बहून्यदृष्टपूर्वाणि। पश्याश्चर्याणि भारत। पश्याश्चर्याणि भारत। इहैकस्थं जगत्कृत्स्नम्। इहैकस्थं जगत्कृत्स्नम्। पश्याद्य सचराचरम्। पश्याद्य सचराचरम्। मम देहे गुडाकेश। मम देहे गुडाकेश। यच्चान्यद्द्रष्टुमिच्छसि। यच्चान्यद्द्रष्टुमिच्छसि। न तु मां शक्यसे द्रष्टुम्। न तु मां शक्यसे द्रष्टुम्। अनेनैव स्वचक्षुषा। अनेनैव स्वचक्षुषा। दिव्यं ददामि ते चक्षुः। दिव्यं ददामि ते चक्षुः। पश्य मे योगमैश्वरम्। पश्य मे योगमैश्वरम्। सञ्जय उवाच। सञ्जय उवाच। एवमुक्त्वा ततो राजन्। एवमुक्त्वा ततो राजन्। महायोगेश्वरो हरिः। महायोगेश्वरो हरिः। दर्शयामास पार्थाय। दर्शयामास पार्थाय। परमं रूपमैश्वरम्। परमं रूपमैश्वरम्। अनेकवक्त्रनयनम्। अनेकवक्त्रनयनम्। अनेकाद्भुतदर्शनम्। अनेकाद्भुतदर्शनम्। अनेकदिव्याभरणम्। अनेकदिव्याभरणम्। दिव्यानेकोद्यतायुधम्। दिव्यानेकोद्यतायुधम्। दिव्यमाल्याम्बरधरम्। दिव्यमाल्याम्बरधरम्। दिव्यगन्धानुलेपनम्। दिव्यगन्धानुलेपनम्। सर्वाश्चर्यमयं देवम्। सर्वाश्चर्यमयं देवम्। अनन्तं विश्वतोमुखम्। अनन्तं विश्वतोमुखम्। दिवि सूर्यसहस्रस्य। दिवि सूर्यसहस्रस्य। भवेद्युगपदुत्थिता। भवेद्युगपदुत्थिता। यदि भासदृशी सा स्यात्। यदि भासदृशी सा स्यात्। भासस्तस्य महात्मनः। भासस्तस्य महात्मनः। तत्रैकस्थं जगत्कृत्स्नम्। तत्रैकस्थं जगत्कृत्स्नम्। प्रविभक्तमनेकधा। प्रविभक्तमनेकधा। अपश्यद्देवदेवस्य। अपश्यद्देवदेवस्य। शरीरे पाण्डवस्तदा। शरीरे पाण्डवस्तदा। ततः स विस्मयाविष्टः। ततः स विस्मयाविष्टः। हृष्टरोमा धनञ्जयः। हृष्टरोमा धनञ्जयः। प्रणम्य शिरसा देवम्। प्रणम्य शिरसा देवम्। कृताञ्जलिरभाषत। कृताञ्जलिरभाषत। अर्जुन उवाच। अर्जुन उवाच। पश्यामि देवांस्तव देवदेहे। पश्यामि देवांस्तव देवदेहे। सर्वांस्तथा भूतविशेषसङ्घान्। सर्वांस्तथा भूतविशेषसङ्घान्। ब्रह्माणमीशं कमलासनस्थम्। ब्रह्माणमीशं कमलासनस्थम्। ऋषींश्च सर्वानुरगांश्च दिव्यान्। ऋषींश्च सर्वानुरगांश्च दिव्यान्। अनेकबाहूदरवक्त्रनेत्रम्। अनेकबाहूदरवक्त्रनेत्रम्। पश्यामि त्वां सर्वतोऽनन्तरूपम्। पश्यामि त्वां सर्वतोऽनन्तरूपम्। नान्तन्न मध्यन्न पुनस्तवादिम्। नान्तन्न मध्यन्न पुनस्तवादिम्। पश्यामि विश्वेश्वर विश्वरूप। पश्यामि विश्वेश्वर विश्वरूप। किरीटिनं गदिनं चक्रिणं च। किरीटिनं गदिनं चक्रिणं च। तेजोराशिं सर्वतो दीप्तिमन्तम्। तेजोराशिं सर्वतो दीप्तिमन्तम्। पश्यामि त्वां दुर्निरीक्ष्यं समन्तात्। पश्यामि त्वां दुर्निरीक्ष्यं समन्तात्। दीप्तानलार्कद्युतिमप्रमेयम्। दीप्तानलार्कद्युतिमप्रमेयम्। त्वमक्षरं परमं वेदितव्यम्। त्वमक्षरं परमं वेदितव्यम्। त्वमस्य विश्वस्य परं निधानम्। त्वमस्य विश्वस्य परं निधानम्। त्वमव्ययः शाश्वतधर्मगोप्ता। त्वमव्ययः शाश्वतधर्मगोप्ता। सनातनस्त्वं पुरुषो मतो मे। सनातनस्त्वं पुरुषो मतो मे। अनादिमध्यान्तमनन्तवीर्यम्। अनादिमध्यान्तमनन्तवीर्यम्। अनन्तबाहुं शशिसूर्यनेत्रम्। अनन्तबाहुं शशिसूर्यनेत्रम्। पश्यामि त्वां दीप्तहुताशवक्त्रम्। पश्यामि त्वां दीप्तहुताशवक्त्रम्। स्वतेजसा विश्वमिदन्तपन्तम्। स्वतेजसा विश्वमिदन्तपन्तम्। द्यावा पृथिव्योरिदमन्तरं हि। द्यावा पृथिव्योरिदमन्तरं हि। व्याप्तं त्वयैकेन दिशश्च सर्वाः। व्याप्तं त्वयैकेन दिशश्च सर्वाः। दृष्ट्वाद्भुतं रूपमुग्रं तवेदम्। दृष्ट्वाद्भुतं रूपमुग्रं तवेदम्। लोकत्रयं प्रव्यथितं महात्मन्। लोकत्रयं प्रव्यथितं महात्मन्। अमीहि त्वां सुरसङ्घा विशन्ति। अमीहि त्वां सुरसङ्घा विशन्ति। केचिद्भीताः प्राञ्जलयो गृह्णन्ति। केचिद्भीताः प्राञ्जलयो गृह्णन्ति। स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः। स्वस्तीत्युक्त्वा महर्षिसिद्धसङ्घाः। स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः। स्तुवन्ति त्वां स्तुतिभिः पुष्कलाभिः। रुद्रादित्या वसवो ये च साध्याः। रुद्रादित्या वसवो ये च साध्याः। विश्वेश्विनौ मरुतश्चोष्मपाश्च। विश्वेश्विनौ मरुतश्चोष्मपाश्च। गन्धर्वयक्षासुरसिद्धसङ्घाः। गन्धर्वयक्षासुरसिद्धसङ्घाः। वीक्षन्ते त्वां विस्मिताश्चैव सर्वे। वीक्षन्ते त्वां विस्मिताश्चैव सर्वे। रूपं महत्ते बहुवक्त्रनेत्रम्। रूपं महत्ते बहुवक्त्रनेत्रम्। महाबाहो बहुबाहूरुपादम्। महाबाहो बहुबाहूरुपादम्। बहूदरं बहुदंष्ट्राकरालम्। बहूदरं बहुदंष्ट्राकरालम्। दृष्ट्वा लोकाः प्रव्यथितास्तथाहम्। दृष्ट्वा लोकाः प्रव्यथितास्तथाहम्। नभस्पृशं दीप्तमनेकवर्णम्। नभस्पृशं दीप्तमनेकवर्णम्। व्यात्ताननं दीप्तविशालनेत्रम्। व्यात्ताननं दीप्तविशालनेत्रम्। दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा। दृष्ट्वा हि त्वां प्रव्यथितान्तरात्मा। धृतिर्न विन्दामि शमं च विष्णो। धृतिर्न विन्दामि शमं च विष्णो। दंष्ट्राकरालानि च ते मुखानि। दंष्ट्राकरालानि च ते मुखानि। दृष्ट्वैव कालानलसन्निभानि। दृष्ट्वैव कालानलसन्निभानि। दिशो न जाने न लभे च शर्म। दिशो न जाने न लभे च शर्म। प्रसीद देवेश जगन्निवास। प्रसीद देवेश जगन्निवास। अमी च त्वां धृतराष्ट्रस्य पुत्राः। अमी च त्वां धृतराष्ट्रस्य पुत्राः। सर्वे सहैवावनिपालसङ्घैः। सर्वे सहैवावनिपालसङ्घैः। भीष्मो द्रोणः सूतपुत्रस्तथासौ। भीष्मो द्रोणः सूतपुत्रस्तथासौ। सहास्मदीयैरपि योधमुख्यैः। सहास्मदीयैरपि योधमुख्यैः। वक्त्राणि ते त्वरमाणा विशन्ति। वक्त्राणि ते त्वरमाणा विशन्ति। दंष्ट्राकरालानि भयानकानि। दंष्ट्राकरालानि भयानकानि। केचिद्विलग्ना दशनान्तरेषु। केचिद्विलग्ना दशनान्तरेषु। सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः। सन्दृश्यन्ते चूर्णितैरुत्तमाङ्गैः। यथा नदीनां बहवोऽम्बुवेगाः। यथा नदीनां बहवोऽम्बुवेगाः। समुद्रमेवाभिमुखा द्रवन्ति। समुद्रमेवाभिमुखा द्रवन्ति। तथा तवामी नरलोकवीराः। तथा तवामी नरलोकवीराः। विशन्ति वक्त्राण्यभिविज्वलन्ति। विशन्ति वक्त्राण्यभिविज्वलन्ति। यथा प्रदीप्तं ज्वलनं पतङ्गाः। यथा प्रदीप्तं ज्वलनं पतङ्गाः। विशन्ति नाशाय समृद्धवेगाः। विशन्ति नाशाय समृद्धवेगाः। तथैव नाशाय विशन्ति लोकाः। तथैव नाशाय विशन्ति लोकाः। तवापि वक्त्राणि समृद्धवेगाः। तवापि वक्त्राणि समृद्धवेगाः। लेलिह्यसेऽग्रसमानः समन्तात्। लेलिह्यसेऽग्रसमानः समन्तात्। लोकान् समग्रान् वदनैर्ज्वलद्भिः। लोकान् समग्रान् वदनैर्ज्वलद्भिः। तेजोभिरापूर्य जगत्समग्रम्। तेजोभिरापूर्य जगत्समग्रम्। भासस्तवोग्राः प्रतपन्ति विष्णो। भासस्तवोग्राः प्रतपन्ति विष्णो। आख्याहि मे को भवानुग्ररूपः। आख्याहि मे को भवानुग्ररूपः। नमोऽस्तु ते देववरप्रसीद। नमोऽस्तु ते देववरप्रसीद। विज्ञातुमिच्छामि भवन्तमाद्यम्। विज्ञातुमिच्छामि भवन्तमाद्यम्। न हि प्रजानामि तव प्रवृत्तिम्। न हि प्रजानामि तव प्रवृत्तिम्। श्रीभगवानुवाच। श्रीभगवानुवाच। कालोऽस्मि लोकक्षयकृत् प्रवृद्धः। कालोऽस्मि लोकक्षयकृत् प्रवृद्धः। लोकान् समाहर्तुमिह प्रवृत्तः। लोकान् समाहर्तुमिह प्रवृत्तः। ऋतेऽपि त्वान्न भविष्यन्ति सर्वे। ऋतेऽपि त्वान्न भविष्यन्ति सर्वे। येव स्थिताः प्रत्यनीकेषु योधाः। येव स्थिताः प्रत्यनीकेषु योधाः। तस्मात् त्वमुत्तिष्ठ यशो लभस्व। तस्मात् त्वमुत्तिष्ठ यशो लभस्व। जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम्। जित्वा शत्रून् भुङ्क्ष्व राज्यं समृद्धम्। मयैवैते निहताः पूर्वमेव। मयैवैते निहताः पूर्वमेव। निमित्तमात्रं भव सव्यसाचिन्। निमित्तमात्रं भव सव्यसाचिन्। द्रोणं च भीष्मं च जयद्रथं च। द्रोणं च भीष्मं च जयद्रथं च। कर्णं तथान्यानपि योधवीरान्। कर्णं तथान्यानपि योधवीरान्। मया हतांस्त्वं जहि मा व्यथिष्ठाः। मया हतांस्त्वं जहि मा व्यथिष्ठाः। युध्यस्व जेतासि रणे सपत्नान्। युध्यस्व जेतासि रणे सपत्नान्। सञ्जय उवाच। सञ्जय उवाच। एतच्छ्रुत्वा वचनं केशवस्य। एतच्छ्रुत्वा वचनं केशवस्य। कृताञ्जलिर्वेपमानः किरीटी। कृताञ्जलिर्वेपमानः किरीटी। नमस्कृत्वा भूय एवाह कृष्णम्। नमस्कृत्वा भूय एवाह कृष्णम्। सगद्गदं भीतभीतः प्रणम्य। सगद्गदं भीतभीतः प्रणम्य। अर्जुन उवाच। अर्जुन उवाच। स्थाने हृषीकेश तव प्रकीर्त्या। स्थाने हृषीकेश तव प्रकीर्त्या। जगत्प्रहृष्यत्यनुरज्यते च। जगत्प्रहृष्यत्यनुरज्यते च। रक्षांसि भीतानि दिशो द्रवन्ति। रक्षांसि भीतानि दिशो द्रवन्ति। सर्वे नमस्यन्ति च सिद्धसङ्घाः। सर्वे नमस्यन्ति च सिद्धसङ्घाः। कस्माच्च तेन न मेरन्महात्मन्। कस्माच्च तेन न मेरन्महात्मन्। गरीयसे ब्रह्मणोऽप्यादिकर्त्रे। गरीयसे ब्रह्मणोऽप्यादिकर्त्रे। अनन्तदेवेश जगन्निवास। अनन्तदेवेश जगन्निवास। त्वमक्षरं सदसत्तत्परं यत्। त्वमक्षरं सदसत्तत्परं यत्। त्वमादिदेवः पुरुषः पुराणः। त्वमादिदेवः पुरुषः पुराणः। त्वमस्य विश्वस्य परं निधानम्। त्वमस्य विश्वस्य परं निधानम्। वेत्तासि वेद्यं च परं च धाम। वेत्तासि वेद्यं च परं च धाम। त्वया ततं विश्वमनन्तरूप। त्वया ततं विश्वमनन्तरूप। वायुर्यमोऽग्निर्वरुणः शशाङ्कः। वायुर्यमोऽग्निर्वरुणः शशाङ्कः। प्रजापतिस्त्वं प्रपितामहश्च। प्रजापतिस्त्वं प्रपितामहश्च। नमो नमस्तेऽस्तु सहस्रकृत्वः। नमो नमस्तेऽस्तु सहस्रकृत्वः। पुनश्च भूयोऽपि नमो नमस्ते। पुनश्च भूयोऽपि नमो नमस्ते। नमः पुरस्तादथ पृष्ठतस्ते। नमः पुरस्तादथ पृष्ठतस्ते। नमोऽस्तु ते सर्वत एव सर्व। नमोऽस्तु ते सर्वत एव सर्व। अनन्तवीर्यामितविक्रमस्त्वम्। अनन्तवीर्यामितविक्रमस्त्वम्। सर्वं समाप्नोषि ततोऽसि सर्वः। सर्वं समाप्नोषि ततोऽसि सर्वः। सखेति मत्वा प्रसभं यदुक्तम्। सखेति मत्वा प्रसभं यदुक्तम्। हे कृष्ण हे यादव हे सखेति। हे कृष्ण हे यादव हे सखेति। अजानता महिमानन्तवेदम्। अजानता महिमानन्तवेदम्। मया प्रमादात् प्रणयेन वापि। मया प्रमादात् प्रणयेन वापि। यच्चावहासार्थमसत्कृतोऽसि। यच्चावहासार्थमसत्कृतोऽसि। विहारशय्यासनभोजनेषु। विहारशय्यासनभोजनेषु। एकोऽथवाप्यच्युत तत्समक्षम्। एकोऽथवाप्यच्युत तत्समक्षम्। तत्क्षामये त्वामहमप्रमेयम्। तत्क्षामये त्वामहमप्रमेयम्। पितासि लोकस्य चराचरस्य। पितासि लोकस्य चराचरस्य। त्वमस्य पूज्यश्च गुरुर्गरीयान्। त्वमस्य पूज्यश्च गुरुर्गरीयान्। न त्वत्समोऽस्त्यभ्यधिकः कुतोऽन्यः। न त्वत्समोऽस्त्यभ्यधिकः कुतोऽन्यः। लोकत्रयेऽप्यप्रतिमप्रभाव। लोकत्रयेऽप्यप्रतिमप्रभाव। तस्मात् प्रणम्य प्रणिधाय कायम्। तस्मात् प्रणम्य प्रणिधाय कायम्। प्रसादये त्वामहमीशमीड्यम्। प्रसादये त्वामहमीशमीड्यम्। पितेव पुत्रस्य सखेव सख्युः। पितेव पुत्रस्य सखेव सख्युः। प्रियः प्रियायार्हसि देव सोढुम्। प्रियः प्रियायार्हसि देव सोढुम्। अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा। अदृष्टपूर्वं हृषितोऽस्मि दृष्ट्वा। भयेन च प्रव्यथितं मनो मे। भयेन च प्रव्यथितं मनो मे। तदेव मे दर्शय देवरूपम्। तदेव मे दर्शय देवरूपम्। प्रसीद देवेश जगन्निवास। प्रसीद देवेश जगन्निवास। किरीटिनं गदिनं चक्रहस्तम्। किरीटिनं गदिनं चक्रहस्तम्। इच्छामि त्वां द्रष्टुमहं तथैव। इच्छामि त्वां द्रष्टुमहं तथैव। तेनैव रूपेण चतुर्भुजेन। तेनैव रूपेण चतुर्भुजेन। सहस्रबाहो भव विश्वमूर्ते। सहस्रबाहो भव विश्वमूर्ते। श्रीभगवानुवाच। श्रीभगवानुवाच। मया प्रसन्नेन तवार्जुनेदम्। मया प्रसन्नेन तवार्जुनेदम्। रूपं परं दर्शितमात्मयोगात्। रूपं परं दर्शितमात्मयोगात्। तेजोमयं विश्वमनन्तमाद्यम्। तेजोमयं विश्वमनन्तमाद्यम्। यन्मे त्वदन्येन न दृष्टपूर्वम्। यन्मे त्वदन्येन न दृष्टपूर्वम्। न वेदयज्ञाध्ययनैर्न दानैः। न वेदयज्ञाध्ययनैर्न दानैः। न च क्रियाभिर्न तपोभिरुग्रैः। न च क्रियाभिर्न तपोभिरुग्रैः। एवं रूपः शक्य अहं नृलोके। एवं रूपः शक्य अहं नृलोके। द्रष्टुं त्वदन्येन कुरु प्रवीर। द्रष्टुं त्वदन्येन कुरु प्रवीर। मा ते व्यथा मा च विमूढभावः। मा ते व्यथा मा च विमूढभावः। दृष्ट्वा रूपं घोरमीदृङ्ममेदम्। दृष्ट्वा रूपं घोरमीदृङ्ममेदम्। व्यपेतभिः प्रीतमनाः पुनस्त्वम्। व्यपेतभिः प्रीतमनाः पुनस्त्वम्। तदेव मे रूपमिदं प्रपश्य। तदेव मे रूपमिदं प्रपश्य। सञ्जय उवाच। सञ्जय उवाच। इत्यर्जुनं वासुदेवस्तथोक्त्वा। इत्यर्जुनं वासुदेवस्तथोक्त्वा। स्वकं रूपं दर्शयामास भूयः। स्वकं रूपं दर्शयामास भूयः। आश्वासयामास च भीतमेनम्। आश्वासयामास च भीतमेनम्। भूत्वा पुनः सौम्य वपुर्महात्मा। भूत्वा पुनः सौम्य वपुर्महात्मा। अर्जुन उवाच। अर्जुन उवाच। दृष्ट्वेदं मानुषं रूपम्। दृष्ट्वेदं मानुषं रूपम्। तव सौम्यं जनार्दन। तव सौम्यं जनार्दन। इदानीमस्मि संवृत्तः। इदानीमस्मि संवृत्तः। सचेताः प्रकृतिं गतः। सचेताः प्रकृतिं गतः। श्रीभगवानुवाच। श्रीभगवानुवाच। सुदुर्दर्शमिदं रूपम्। सुदुर्दर्शमिदं रूपम्। दृष्टवानसि यन्मम। दृष्टवानसि यन्मम। देवा अप्यस्य रूपस्य। देवा अप्यस्य रूपस्य। नित्यं दर्शनकाङ्क्षिणः। नित्यं दर्शनकाङ्क्षिणः। नाहं वेदैर्न तपसा। नाहं वेदैर्न तपसा। न दानेन न चेज्यया। न दानेन न चेज्यया। शक्य एवं विधो द्रष्टुम्। शक्य एवं विधो द्रष्टुम्। दृष्टवानसि मां यथा। दृष्टवानसि मां यथा। भक्त्या त्वनन्यया शक्यः। भक्त्या त्वनन्यया शक्यः। अहमेवं विधोऽर्जुन। अहमेवं विधोऽर्जुन। ज्ञातुं द्रष्टुं च तत्त्वेन। ज्ञातुं द्रष्टुं च तत्त्वेन। प्रवेष्टुं च परन्तप। प्रवेष्टुं च परन्तप। मत्कर्म कृन्मत्परमः। मत्कर्म कृन्मत्परमः। मद्भक्तः सङ्गवर्जितः। मद्भक्तः सङ्गवर्जितः। निर्वैरः सर्वभूतेषु। निर्वैरः सर्वभूतेषु। यः स मामेति पाण्डव। यः स मामेति पाण्डव। ॐ तत्सदिति। ॐ तत्सदिति। श्रीमद्भगवद्गीतासु। श्रीमद्भगवद्गीतासु। उपनिषत्सु। उपनिषत्सु। ब्रह्मविद्यायां। ब्रह्मविद्यायां। योगशास्त्रे। योगशास्त्रे। श्रीकृष्णार्जुनसंवादे। श्रीकृष्णार्जुनसंवादे। विश्वरूपदर्शनयोगो नाम। विश्वरूपदर्शनयोगो नाम। एकादशोऽध्यायः। एकादशोऽध्यायः। श्रीकृष्णार्पणमस्तु। श्रीकृष्णार्पणमस्तु।